ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। सर्वेषां नमस्कारः, सुप्रभातम्। वयं मुण्डकोपनिषदः द्वितीयमुण्डकस्य अन्तिमभागे स्मः। ततः वयं प्रारम्भं कुर्मः। सप्तमः मन्त्रः अस्ति। अहं वदामि, सर्वे म्यूट् मध्ये भूत्वा अनुवदामः। यः सर्वज्ञः सर्ववित् यस्यैष महिमा भुवि दिव्ये ब्रह्मपुरे ह्येषः व्योम्न्यात्मा प्रतिष्ठितः। मनोमयः प्राणशरीरनेता प्रतिष्ठितोऽन्ये हृदयं सन्निधाय तद्विज्ञानेन परिपश्यन्ति धीराः। आनन्दरूपम् अमृतं यद्विभाति यः सर्वज्ञः सर्वविद्यस्यैष महिमा भुवि दिव्ये ब्रह्मपुरे ह्येषः व्योम्न्यात्मा प्रतिष्ठितः। सः आत्मा दिव्ये ब्रह्मपुरे प्रतिष्ठितः। ब्रह्मपुरम् इत्युक्ते हृदयं। ब्रह्म यस्मिन् पुरे प्रकाशते तत् ब्रह्मपुरम्। शरीरमेव वस्तुतया ब्रह्मपुरम् इति वक्तुं शक्यते। नवद्वारे पुरे देहि नैव कुर्वन् न कारयन् इति गीतायां वदति। नवद्वारपुरम् एतत् ब्रह्मपुरम्। तस्मिन् हृदय व्योम्नि हृदयाख्यं व्योम चिदाकाशः एषः आत्मा तस्मिन् आकाशे प्रतिष्ठितः। प्रतिष्ठितः इत्युक्ते अर्थः कः? उपलभ्यमानः। तत्र वयं प्राप्तुं शक्नुमः। तत्र साक्षात् स्वरूपतया तत् अनुभूयमानम् अस्ति। हृदये एव एतं दिव्यं पुरुषं वयम् अनुभोक्तुं शक्नुमः। कथं? सः कथमस्ति? सर्वज्ञः सर्ववित्। एतत् सर्वं पूर्वमेव वयं दृष्टवन्तः। पूर्वमेव अस्माभिः एतदुक्तम्। अतः यः सर्वज्ञः, यः सर्ववित्, द ओम्निशियंट बीइंग, यः सर्ववित्, सर्वमपि ज्ञप्तिरूपेण यः जानाति, सर्वमपि यः विशेषेण जानाति, सर्ववित्। यः सर्वज्ञः, यः सर्ववित्, तादृशम् अस्ति तत् ईश्वरतत्त्वं। तस्य ईश्वरस्य महिमा। एषः प्रपञ्चः एव तस्य ईश्वरस्य महिमा अस्ति। यस्य ईश महिमा भुवि, यस्य इमे द्यावा पृथिव्यौ शासने विधृते तिष्ठतः सूर्याचन्द्रमसौ यस्य
शासने अलातचक्रवत् अजस्रं भ्रमतः इति भाष्यकारः लिखति। तस्य कारणेनैव सूर्यः, चन्द्रः, नक्षत्रम्, आकाशः, गोलाः एते सर्वे दृश्यन्ते। तादृशः भगवान् यस्य महिमा भुवि यः लोके सर्वज्ञः अस्ति, एवं महिमयुक्तः सः देवः दिव्ये द्योतनवति सर्वबौद्ध प्रत्ययकृत द्योतने ब्रह्मपुरे ब्रह्मणः अत्र चैतन्य स्वरूपेण इत्यभिव्यक्तत्वात् ब्रह्मणः पुरं हृदय पुंडरीकम् इति भाष्यकारः वदति। तस्मिन् हृदय पुंडरीके प्रकाशते तत्स्वरूपं, तस्मिन् चिदाकाशे एतत् स्वरूपं प्रकाशमानम् अस्ति। तं प्रकाशमानम् आत्मानमेव वयं किं कृतवन्तः? आच्छादितवन्तः बहुभिः वस्तुभिः। केन केन आच्छादितम् इति अत्रैव सः वर्णयति। मनोमयः प्राण शरीरनेता प्रतिष्ठितो अन्ने हृदयं सन्निधाय तद्विज्ञानेन परिपश्यन्ति धीराः आनन्दरूपम् अमृतं यद्विभाति। केन केन आच्छादितं? यथा वयम् एकं बनियन् धरामः, तदुपरि एकं युतकं धरामः, उपरि एकं कोट् धरामः। एवम् एतदात्मस्वरूपं मनोमयेन, मनोमयमस्ति। मनः इति एकम् आवरणं, मनसा आवृतं कृत्वा, प्राणैः आवृतं कृत्वा, तदुपरि अन्नम्, एतैः सर्वैः अपि आत्मस्वरूपम् आच्छादितम् अस्ति। मनोमयः, मनसः कारणेन आत्मा मनोमय, मयट् इति प्रत्ययः, तस्य तात्पर्यम् एवं भवति, सम्पूर्णं मनः इव भाति। सम्पूर्णं मनः न, सम्पूर्णं मनः इव यत्र भवति तद् मनोमयम्। अतः यत् आत्मस्वरूपं पश्यति चेत् मनः इव भवति। वयं वदामः तैलमयं, जलमयं, प्रातःकाले चायं जलमयम् इति वदति। जलमेव यत्र अधिकमस्ति तत् मयट्। एवं मनोमयमस्ति एतत् स्वरूपम्। आत्मा मनोमयः इव भासते। अन्तः आत्मा यत् शुद्ध चैतन्यं चित् स्वरूपम् इति पश्यतु इत्युक्ते वयं कथं पश्यामः? सः आगतः, एषः आगतः, तत् करणीयमस्ति, एतत् कार्यं करणीयमस्ति, तत्र गन्तव्यम्, अत्र गन्तव्यम्, एवं सर्वे विचाराः। एषः मनोमयः। तेन मनोमयेन ज्ञायते एव तत् स्वरूपम्। एकः सिनेमा द्रष्टुं गतः, तस्य गुरुः तम् उक्तवान्, भवान् सार्ध 2 घण्टाः यावत् स्क्रीन् विहाय अन्यत् किमपि न पश्येत् इति। एवम् एकां साधनां करोतु, स्क्रीन् दर्शन साधना। आरम्भे एषः अपि बहु प्रयत्नं कृतवान्, किन्तु स्क्रीन् द्रष्टुमेव अशक्यमासीत्। किञ्चित् कालं स्क्रीन् दृष्टवान्, अनन्तरं सः सिनेमा मध्ये एव निमग्नः जातः। प्रत्यागमनसमये गुरुः पृष्टवान्, भवान् चित्रं दृष्टवान् वा अथवा तां जवनिकां दृष्टवान् वा? सः उक्तवान्, अहम् आरम्भे किञ्चित् स्क्रीन् दृष्टवान्, किन्तु अनन्तरम् अहं द्रष्टुं न शक्तवान्। तर्हि भवान् किं दृष्टवान्? चित्रमेव दृष्टवान्, तत्र फिल्म् एव दृष्टवान्। इत्युक्ते जवनिकां विना अन्यत् किं दृष्टवान्? फिल्म् दर्शनम् इति नाम्ना स्क्रीन् दर्शनमेव वस्तुतया आसीत्, किन्तु जवनिकां भवान् कथं दृष्टवान्? चित्ररूपेण दृष्टवान्, अथवा जवनिकां तत्रत्य कथापात्ररूपेण दृष्टवान्, अथवा जवनिकाम् एमोशन् रूपेण दृष्टवान्, जवनिकां कामेडी ट्राजेडी इति रीत्या दृष्टवान्। वस्तुतया जवनिकायाः परिवर्तनं न जातं, तत् अपरिवर्त्यं सत् भवतः अन्तः कामेडी ट्राजेडी एतत् सर्वं जनयति। दृष्टं तु तद्वस्तु एव। अतः आत्मा एव मनोमय रूपेण दृष्टः। मनोमय रूपेण अन्तः बहु किमपि दृश्यते खलु। तस्य सर्वस्य पृष्ठतः मनोमयेन अबाधित स्वरूपतया चित् स्वरूपं प्रकाशमानम् अस्ति। वेळि ओळि इति वदति। सः आकाशः अन्तः
प्रकाशमानतया देदीप्यमानतया अस्ति। तत् एव मनोमय प्राणशरीर नेता। शरीरस्य तथा अस्माकं शरीरस्य अन्तः या एषा इलेक्ट्रिक् शक्तिः इव विद्युत् शक्तिः इव प्राणशक्तिः अस्ति, तस्य प्राणस्यापि एषः नेता अस्ति। स एव एतस्य सर्वस्य मानिटर् अस्ति। पृष्ठतः स्थित्वा नियमनकर्ता ईश्वरः प्राणशरीर नेता। सः कुत्र उपविष्टः अस्ति? प्रतिष्ठितो अन्ने हृदयं सन्निधाय। एवं पश्यति चेत् सर्वमपि फुड मैटर एव। अन्ने अन्ने प्रतिष्ठितः। एकस्य मनुष्यस्य शरीरं वस्तुतया अन्यस्य मनुष्यस्य भोजनम्। एका मक्षिका एवं गच्छति, तां मक्षिकाम् एका गृहगोधिका खादति। वयम् एतत् प्रतिदिनं पश्यामः। एषा एव प्रकृतिः। अस्माकं शरीरम् इति वयं वदामः, किन्तु तत् शरीरम् अन्यस्य कस्यापि ब्रेक्फास्ट् अस्ति अथवा लञ्च् अस्ति। अन्य रिलिजियन् मध्ये सर्वे वदन्ति ईश्वरः मनुष्यस्य उपभोगाय एतं सम्पूर्णं प्रपञ्चमपि सृष्टवान्, प्राणिनां निर्माणं कृतवान् इति। किन्तु समानं वाक्यं वदति व्याघ्रः अपि सिंहः अपि। मनुष्यः अस्माकं भोजनाय एव निर्मितः। एषः न अङ्गीकरोति, एषः अस्माकं समीपमेव न आगच्छति। अतः वदति अहस्तानि सहस्तानाम् अपदानि चतुष्पदां फल्गूनि तत्र महतां जीवो जीवस्य जीवनं। भागवतं वदति एकः जीवः अन्यस्य जीवस्य भोजनमस्ति, जीवनमस्ति। अतः अस्य शरीरस्य किं नाम? अन्नम् इति नाम। वयं मार्गे पश्यामः, कदाचित् एकं वाहनं शुनकस्य उपरि सर्वं गच्छति, तस्य भोजनं काकाः आगत्य कुर्वन्ति। अस्माकं तु जुगुप्सा भवेत्, किन्तु प्रकृतौ तत् अन्यस्य एकस्य भोजनमस्ति इति वयं यथा पश्यामः, तथा मनोमयः प्राण शरीर नेता प्रतिष्ठितो अन्ने अन्ने प्रतिष्ठितः अस्ति। कुत्र अस्ति? हृदयं सन्निधाय। वस्तुतः एतदेकमेव आश्चर्यमस्ति। वयं तत्स्वरूपम् अखण्डं पूर्णम् इति वदामः, पुनः तत् शरीरे अस्ति इत्यपि वदामः। वस्तुतः एवमेव वक्तुं शक्यते। तादृशमेव तत् लोकेट् करणीयमपि। तस्मिन् मार्गे अन्वेषणं कुर्मः चेदेव ज्ञायते। अन्यथा एतत् सर्वं विद्यालये क्रमेण पठित्वा ट्राक् मध्ये अन्वेषणं कुर्मः चेत् अस्माकं प्राप्तुं न शक्यते, तद् अवगमनं न भवति। तत् स्वरूपं हृदये एव सन्निधानं करोति, तत् हृदये एव अवैलबल् अस्ति। सः सर्वव्यापी चेदपि कुत्र उपलभ्यते इत्युक्ते हृदये एव उपलभ्यते। हृदयं सन्निधाय तद्विज्ञानेन हृदयस्थाने तत् ज्ञातं चेत् किं कुर्वन्ति? परिपश्यन्ति धीराः। अल्टिमेट्लि वयं जानीमः के परिपश्यन्ति? धीराः। कथं पश्यन्ति? आनन्दरूपम् अमृतं यद् विभाति। आनन्दरूपतया, अमृतस्वरूपतया, आनन्दतया तत् हृदये प्रकाशमानम् अस्ति। हृदय अवस्थानमेव हि आत्मनः स्थितिः, न हि आत्मनः स्थितिः अन्ने इति भाष्यकारः वदति। अन्ने आत्मनः स्थितिः न, हृदये एव आत्मा दृश्यते। अन्ने प्रतिष्ठितः इति वदामः, यतः हृदयं शरीरे विद्यमानमिव भवति, किन्तु हृदयस्य स्पर्शं कृत्वा पश्यति चेत् ज्ञायते तत् तस्मिन् हृदये समग्रः अपि ब्रह्माण्डः अस्ति। तत्र तस्मिन् हृदये तत् हृदयस्थानं प्राप्तुम् एषः एव मार्गः। सामान्यतया एकम् उदाहरणं वदामः इत्युक्ते वयम् अत्र प्रकोष्ठे उपविष्टाः, तत्र बहिः आकाशः द्रष्टव्यः। एक उदाहरणं चिन्तयतु। तस्मिन् प्रकोष्ठे एकं रन्ध्रं कृत्वा वदामः आकाशः कुत्र इत्युक्ते, अथवा वातायनद्वारा इति चिन्तयतु। तद्वारा वयम् आकाशं दर्शयितुं शक्नुमः। किन्तु आकाशं दर्शयितुम् इत्युक्ते आकाशः रन्ध्रे अस्ति वा? नास्ति।
किन्तु सः आकाशः रन्ध्रद्वारा दृश्यते। तस्मिन् रन्ध्रे एव आकाशः अवैलबल अस्ति, किन्तु सः आकाशः रन्ध्रे नास्ति। एवमेव अस्मिन् हृदयस्थाने एव वयं चिदाकाशं पश्यामः, किन्तु सः अनन्तः आकाशः हृदयाकारेण दृश्यते। ज्ञानानन्तरं तत् स्पृशामः चेत् तत् अनन्तवस्तु, अखण्डपूर्णवस्तु। तद्विज्ञानेन, विज्ञानेन इत्युक्ते शास्त्र आचार्य उपदेश जनितेन शम दम ध्यान सर्वत्याग वैराग्योद्धूतेन परिपश्यन्ति, सर्वतः पूर्णं पश्यन्ति, उपलभन्ते धीराः। कथं जानाति? शम दमादिभिः अस्माकं चित्तं शुद्धं सत् शास्त्रेण तथा आचार्य वचनेन च उपदिष्ट ज्ञान स्पष्टता कारणेन सर्वसंग परित्यागेन शुद्धेन चित्तेन सम्यक् ज्ञान एतत् ज्ञानं प्राप्तव्यं चेत् एतावत् प्रीरेक्विसिट् अस्ति। यः कोऽपि आगत्य एवम् एतत् स्वीकर्तुं न शक्नोति। परिपश्यन्ति, सर्वतः पूर्णं पश्यन्ति, उपलभन्ते। अत्र समाधि अनुभवमेव शंकराचार्यः एकत्र वदति। कथमस्ति इत्युक्ते सर्व अनर्थ दुःख आयास प्रहीणं। सः आत्मानुभवः कथमस्ति इत्युक्ते वयं वस्तुतया अज्ञानेन बहु अनर्थान् सम्पादितवन्तः। अर्थान् सम्पादितवन्तः वा न वा, बहूनि दुःखानि प्राप्तवन्तः। शरीरं, शरीरे विद्यमानाः समस्याः, मनः, मनसि विद्यमानाः समस्याः, जीवने विद्यमानाः समस्याः, लोके विद्यमानाः समस्याः, ततः प्राप्ताः बहवः आयासाः। तत्सर्वं वयं वस्तुतया सुषुप्तौ टेम्परवरिली अभावकरणं कुर्मः। यावद्वा कष्टं भवतु, रात्रौ निद्रां करोति चेत् तत् कुत्र गतं? निद्रया न ज्ञायते। कारागृहे निद्रां करोतु अथवा गृहे निद्रां करोतु, सर्वं समानमेव। जागरणानन्तरमेव ओ एतत् जैल् अस्ति, एतत् गृहमस्ति इति ज्ञायते। अतः तत्र गमने सर्व आयास दुःख प्रहीणम्। एषः यद्यद् आयासेन सम्पादितवान् तत् टार्चर् सर्वं हील् करोति, तत् हृदयस्थानम्। एक हीलर् अस्ति, तत् हृदयस्थानम्। कञ्चित् कालं वा हील् कृत्वा तं प्रेषयति। इदानीम् एतेन आत्मज्ञानेन एतस्य चित्तं हृदये यदा निमग्नं भवति, तस्मिन् हृदयस्थाने आत्मानं ज्ञात्वा तत् स्थानम् अपि अत्यक्त्वा यदा एषः तत्रैव सन्निष्ठाम् अनुभवति, तदा तत् वदामः वयम् आनन्दस्वरूपम्, आनन्दरूपम्। आनन्दरूपम् इत्युक्ते किं? यथा पूर्वमुक्तं, सर्व अनर्थ आयास दुःख प्रहीणम्। सर्वान् अनर्थान् विनिवार्य, सर्वाणि दुःखानि निवार्य, ततः प्राप्यमानान् सर्वान् अपि आयासान् विनिवर्त्य वयं तिष्ठामः। वस्तुतया एकं लघु कार्यं लोके कर्तुमपि कियत् कष्टम् अनुभोक्तव्यमस्ति। कति विधाः समस्याः सम्मुखीकरणीयाः भवन्ति। उत्तमकार्यमेव वदामि। सुखम् इति हेडिङ्ग् मध्ये एव वयं चिन्तयामः चेदपि तस्य अधः कतिविधानि कष्टानि अस्माभिः अमेरिकां गन्तुं वीसा प्राप्तव्या, पुत्रः पुत्री तत्र सुखकरकार्यं, किन्तु तदर्थं कियत् कष्टम् अनुभवन्ति अस्माकं वृद्धाः, कीदृशक्लेशान् अनुभवन्तः सन्ति। एकं सुखम् इति हेडिङ्ग् मध्ये एव कतिविधानि दुःखानि वयम् अनुभवामः। सा तृष्णा अस्मान् सर्वान् अपि बध्नाति, बहुविधानि कष्टानि ददाति। अतः सर्वान् आयासान् विनिवर्त्य अस्मान् आनन्दस्वरूपम् अमृतं यद्विभाति, विशेषेण अमृतस्वरूपेण भाति। अतः आत्मनः स्वरूपमेव अमृतम् इति मरणरहित वस्तुरूपेण, पूर्ण वस्तुरूपेण यत् अस्य अन्तः सत्तारूपेण भगवत् स्वरूपेण प्रकाशते, तत् स्वरूपम् एषः शिष्यः गुरूपदेशजनित ज्ञानेन
अमृतस्वरूपतया जानाति। उपाधिजन्य शरीरम इति कांपौंड वाल अंतः विद्यमानम अहम इति बोधम उपाधिरहित सीमा रहित अखंड अनंत पूर्ण वस्तु रूपेण जानाति। यदा भवान् तत् रेकग्नैज करोति लिमिटेड सेल्फ इति उपाधिना शरीरेण मनसा इंद्रियैः वा परिच्छिन्न रूपेण विद्यमानं यदा तत्र गत्वा हृदये स्पृशति तस्य आनन्दं यदा अनुभवति तदा जानाति तत् शरीरेण मनसा इंद्रियैः परिच्छिन्नं वस्तु नास्ति, तत् डिविशनलेस पूर्णम् अस्ति, होल अस्ति। भवतः निजं स्वरूपं शरीररहितं मनोरहितं अहंकाररहितं तथा तस्य सीमा एव नास्ति इति यदा जानाति तत् ब्रह्मस्वरूपमेव इति प्रत्यभिज्ञानेन भवान् मुक्तः भवति। भवतः सर्वाः ग्रन्थयः अज्ञान ग्रन्थयः कर्तिताः भवन्ति। तस्य वस्तुनः ज्ञानेन अन्तः विद्यमानानि रमण भगवान् एकं पदं वदति अज्ञान अलैवुगळ इति सः पदप्रयोगं करोति। लघु लघु पर्याप्तानि अज्ञानानि अस्मान् पीडयितुं, लघु एकम् अज्ञानं पर्याप्तम् अस्मान् चालयति, तद् सम्पूर्णतया अस्माकं जीवनं ड्रैन् करोति, तत्रत्य शक्तिं निष्कासयति, किमपि किमपि अस्माकं चित्तविभ्रमं कारयति। लघु लघु विषयेषु विद्यमानैः अज्ञानशकलैः जीवने वयं बहु टाइम वेस्ट कुर्मः। तत्रैव अस्माकं श्रद्धाम् अनन्तरम् एतद् आत्मस्वरूपं प्रति कदा वयं प्रत्यागन्तुं शक्नुमः? अनावश्यकेषु कार्येषु गत्वा वयं इन्वाल्व्ड् भवामः, कष्टम् अनुभवामः। एवं बहूनि कार्याणि तत्र सन्ति। एषः अविद्या समूहः किं करोति? अस्माकं हृदये एकां ग्रन्थिं करोति। तदेव अग्रिममन्त्रे वदति, एकं नाट् करोति, मुडिच् अज्ञान ग्रन्थिः हृदय ग्रन्थिः। तामेव उपनिषत् हृदय ग्रन्थि पदेन वदति। एषः प्रसिद्धः मन्त्रः अस्ति, भागवते अस्ति अपि एषः मन्त्रः, किञ्चित् भिन्नरूपेण अस्ति। अहं वदामि, सर्वे म्यूट् मध्ये भूत्वा अनुवदामि। भिद्यते हृदय ग्रन्थिः छिद्यन्ते सर्व संशयाः क्षीयन्ते च अस्य कर्माणि तस्मिन् दृष्टे परावरे। तस्मिन् परावरे दृष्टे तत् परम अवरम एतदेव तायुमानवर् एतत् स्वीकृत्य परापरमे परापरमे इति वदति। परम अस्ति अवरम अस्ति। तत् परावरं यदा दृष्टं भवति तदा अस्माकं सर्वे संशयाः नश्यन्ति। पररूपेण अवररूपेण च विद्यमानं दृश्यमानम्। अवरं नाम सेकेंडरी, किञ्चित् नीचम्। पश्यामः चेत् अवरस्वरूपेण अज्ञानस्वरूपेण विद्यमानः एषः प्रपञ्चः एव अस्ति। परं न दृश्यते, अवरमेव दृश्यते। गुरूपदेशेन एषः किं जानाति? परस्वरूपं किम् इति जानाति। परस्य ज्ञानानन्तरं लोकं प्रति यदा व्यवहारार्थम् आगच्छति तदा सः एतदपि भिन्नतया न पश्यति। एतत् पूर्णं, पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेव अवशिष्यते। एवं वैचित्र्य वैविध्य पूर्णे प्रपंचे वैविध्यमस्ति, वैचित्र्यमस्ति। अत्र पूर्णत्वं कुत्र अस्ति? पूर्णत्वं एषः द्रष्टुं न शक्नोति। एषा अविद्या माया मिथ्या इति निषेधं कृत्वा तदपसार्य मनः इन्द्रियाणि इति सर्वाणि अपि उन्मुखानि कृत्वा हृदये कमपि संगं विना पूर्णरूपेण विद्यमानस्य तस्यैव स्वरूपस्य साक्षात्कारं करोति। एवं साक्षात्कारेण तत् पूर्णम् इति ज्ञानं बहु सरलं भवति। तस्य पूर्णत्वस्य प्राप्ति अनन्तरं
अत्र आगत्य लोकमागत्य प्रपञ्चमागत्य दर्शने सः जानाति एतदपि पूर्णमेव अस्ति, तदपि पूर्णं, पूर्णमदः पूर्णमिदं, तदपि पूर्णं, एतदपि पूर्णम्, आत्मस्वरूपमपि पूर्णं, प्रपञ्चोऽपि पूर्ण एव। कथम् एतत् पूर्णमिति वक्तुं शक्यते? तद् पूर्णमिति ज्ञायते। एतत् कथं पूर्णं भवति? एकम् उदाहरणं वदन्ति। सामान्यतया संख्यासु 0 अस्ति, तत् वयं वदामः पूर्णम् इति। अतएव ऋषयः तस्य अन्ये एक नाम दत्तवन्तः, पूज्यम् इति वयं वदामः, तमिळ् मध्ये वदामः। अतः वयमपि पूज्यं भवामः चेत् पूर्णाः भवामः। पूज्यम् इत्युक्ते किम् इति एक क्वश्चन्। आहत्य कति संख्याः सन्ति इति एक प्रश्नं करोतु, कतिचित् उत्तराणि आगच्छन्ति? इन्यूमरबल् संख्याः सन्ति इति भासेत। केचन जनाः वदन्ति 9 एव संख्याः सन्ति। एक्चुअली पश्यामः चेत् एका एव संख्या अस्ति। का संख्या? एकम्। एकम् इति एका संख्या एव अस्ति। एकं प्लस् एकम् इति यदा भवति 2 भवति, तत्र इतोपि एकं योजयामः चेत् 3 भवति, तत्र इतोपि एकत्वसंख्याम् इतोपि योजयित्वा 4 भवति। एवं इन्फिनिट्लि तत् गच्छति। एक्चुअली एका एव संख्या अस्ति, तत् एकम्। एकमेव अस्ति चेत्, एकम् इति एकमेव अस्ति चेत् तद् एकम् इति वक्तव्यं वा अथवा पूज्यम् इति वक्तव्यं वा? एकमेव अस्ति चेत् तद् कथम् एकं भवति? तत् किमर्थं पूज्यम् इति न वक्तव्यम्? वस्तुतः एतद् उभयमपि समानमेव, एकमपि समानमेव, पूज्यमपि समानमेव। अतएव तत्र शून्यम् इति वक्तुं न शक्यते इति वयम् अवगच्छामः। भवतु। इदानीं 0 इति अस्ति, तत् कथं वयं लिखामः? तस्याः संख्यायाः एक वैशिष्ट्यम् अस्ति। किं वैशिष्ट्यं? तद् यदा वयम् एवं लिखामः, एकत्र आरम्भं कृत्वा अन्यत्र तत् समाप्तं भवति, तत् सर्कल् पूर्णं भवति, कम्प्लीट् भवति। अन्य संख्याः यदा वयं लिखित्वा पश्यामः, तस्य शिरः भवति, पुच्छं भवति। एकम् इति लिखतु, अथवा 2 इति लिखतु, अथवा 3 इति लिखतु, पूर्णं कम्प्लीट् न भवति। शून्यं पूज्यम् इति लिखति चेत् कम्प्लीट् भवति। इतोपि एका संख्या अस्ति, तदपि पूर्णमेव। का संख्या सा? किन्तु किञ्चित् वक्ररीत्या अस्ति। का संख्या इत्युक्ते 8। 8 इति संख्या अपि कीदृशी संख्या इत्युक्ते पूर्णसंख्या। कथं? किञ्चित् वक्ररूपेण पूर्णं भवति। वक्ररूपेण तद् आगत्य अत्र तिष्ठति। 8 इति संख्या प्रपञ्चसूचकसंख्या अस्ति। भिन्ना प्रकृतिः अष्टधा इति भगवान् गीतायाम् उक्तवान्। इदानीम् अस्माकं गृहे कुक्कर् ग्यास्केट् अस्ति किल, कुक्कर् ग्यास्केट्, तत् स्वीकरोति चेत् तद् कथमस्ति इत्युक्ते 0 इव अस्ति। वयं सामान्यतया क्रीडां कृत्वा पश्यामः, तद् वक्रं करोति चेत् तद् 8 इव भवति, एवं भवति। तत् त्यजति चेत् शून्यं भवति। दृष्टवन्तः किल? मलयाळे एकवाक्यं वदन्ति, एट्टुं पोट्टुम् अर्यात्तवन् इति वदति। यः किमपि किञ्चिदपि न जानाति तं वदति एषः एट्टुं पोट्टुं न जानाति। एट् इत्युक्ते किं? प्रपञ्चः। पोट् इत्युक्ते किं? तत् बिन्दुरूपेण, तत् पूर्णरूपेण विद्यमानं तत्। यः एट् इति मायामपि न जानाति, पोट् इत्युक्ते ब्रह्म, एतद् उभयमपि न जानाति, सः किमपि न जानाति इति वदति। अतः एट्टुं पोट्टुं जानाति चेत् पूर्णता भवति। पोट् इत्युक्ते किम्? अन्तः विद्यमाना सा चित्। एट् इति बहिः विद्यमानम् अस्ति। अतः अन्तः विद्यमानं तद् ब्रह्मस्वरूपं, तथा बहिः दृश्यमानः एषः प्रपञ्चः इति एतद् उभयमपि जानाति चेत् अस्माकं कम्प्लीट् भवति, पूर्णता भवति। अनयोः उभयोः ज्ञानमेव परावरं। तस्मिन् दृष्टे परावरे इति अस्मिन् मन्त्रे यः अन्तिमः शब्दः अस्ति तत् तदेव सूचयति। परमपि अवरमपि एतद् उभयमपि नामरूपात्मकतया
व्याकृततया दृश्यमानं तथा अव्याकृततया चित्स्वरूप रूपेण अस्ति भाति प्रियम् इति रूपेण अनुभूयमानं तत् वस्तु च समान वस्तु रूपेण यदा जानाति। यथा समुद्रे विद्यमानाः सर्वे तरंगाः बुद्बुदाः फेनाः इत्यादयः सर्वेपि जलमेव इति तत् एकतत्त्वज्ञानम् अद्वैतज्ञानं यदा भवति तदा अस्माकं हृदये विद्यमानाः ताः सर्वाः अपि ग्रन्थयः भिद्यन्ते। भिद्यते हृदय ग्रन्थिः। बन्धनं कर्तुं स्थलमस्ति चेदेव किल ग्रन्थिः भवति। स्थलमेव गतं चेत् ग्रन्थिः कुत्र भवति? अद्वैतज्ञानेन अद्वयस्थितौ भिद्यते हृदय ग्रन्थिः, छिद्यन्ते सर्व संशयाः। ज्ञानं यदा अस्माकम् अन्तः आगच्छन्ति तदा तत् किं करोति? सर्वेषां सन्देहानां छेदनं करोति। सर्वे सन्देहाः रूटेड आउट, समूलं नाशिताः भवन्ति। क्षीयन्ते च अस्य कर्माणि, अस्य कर्माणि सर्वाणि कर्माणि अपि डिसपियर् भवन्ति। यतः कर्ता अपेक्षितः खलु। कर्ता भोक्ता इति अस्ति चेदेव भवति। कर्ता कः? करोति कर्मेति नरो विजानन् बाध्यो भवेत् कर्मफलं च भोक्तुं विचारभूता हृदि कर्तृता चेत् कर्मत्रयं नश्यति सैव मुक्तिः। विचारेण एतत् कर्तृत्वं गतं चेत् तस्य कर्म अपि गतम्। कर्माणि अपि तस्य क्षीणानि भवन्ति। कदा? यदा तत् परावरं दृष्टं तदा। भागवतं किं वदति इत्युक्ते तत्र परावर शब्दं किञ्चित् परिवर्तयति भागवत। भिद्यते हृदय ग्रन्थिः, छिद्यन्ते सर्व संशयाः, क्षीयन्ते चास्य कर्माणि दृष्ट एव आत्मनि ईश्वरे इति वदति। अत्र स्पष्टतां प्राप्तुमेव एतस्मिन् विषये भवान् स्पष्टतां प्राप्नोतु इत्यतः एव परावर शब्दस्य व्याख्यानरूपेण अन्तिमां पङ्क्तिं परिवर्तयति भागवतम्। व्यासभगवान् भाष्यरूपेण वदति, यदा एतत् आत्मस्वरूपमेव भवान् ईश्वरः इति यदा पश्यति तदा सर्वमपि नश्यति। अस्य अन्तः विद्यमानं यत् तत् सः व्यक्तित्वबोधः, तद् इंडिविजुअल सेन्स् अस्ति, तत् वयम् इंडिविजुअल सेन्स् इति मिस्अप्रहेण्ड् कुर्मः। तत् वस्तुतया अखण्डं सच्चिदानन्दं वस्तु अस्ति। ईश्वरात् ऋते अन्यत् नास्ति इति यदा दृढं करोति तदा अज्ञानस्य सर्वाः अपि ग्रन्थयः नाट्स् अपि कर्तिताः भवन्ति। सर्वे सन्देहाः गताः। कर्मणां फलानि अपि अदृश्यानि भवन्ति। भवान् फ्री भवति, भवान् मुक्तः भवति, सर्वमपि निर्विण्णं भवति, भवान् समग्रतया मुक्तः। तम् आत्मानमेव भगवत् स्वरूपतया आत्मनो भगवद्भावम् इति भागवतं वदति। भगवतः ज्ञानम् इत्युक्ते कः अर्थः? आत्मानम् इदानीं भवान् शरीर मनो बुद्धि अहंकार रूपेण जीवः इति चिन्तयन् अस्ति। शरीरं नास्ति चेदपि अन्तः काम क्रोध लोभादययुक्तः जीवः एषः इत्येव भवान् चिन्तयन् अस्ति। नो चेत् किं चिन्तयति? अन्तः कापि देवता अस्ति इति। एतादृशान् सर्वान् विचारान् परित्यज्य एतम् आत्मानं यदा भवान् भगवत् स्वरूपम् इति जानाति तदेव जानातु इति वदति अस्माकं शास्त्रम्। भगवत् स्वरूपमेव अस्ति, भगवानेव भवतः अन्तः अस्ति, अन्तः अपि बहिः अपि भगवानेव अस्ति इति यदा जानाति तदा श्रुतिगीता वदति, बृहदुपलब्धमेतदवयन्त्यशेषतया यत उदयास्तमयौ विकृतेर्मृदि विकृतात् अत ऋषयो दधुः त्वयि मनोवचनाचरितं कथम यथा भवन्ति भुवि दत्तपदानि नृणाम्। भागवते श्रुतिगीता वदति, एतद् बृहत् इति उच्यमानं ब्रह्म एव अन्तः नित्यसिद्धरूपेण अस्ति। सर्वं निवारितं चेदपि तदेव अस्ति।
अस्य विच्छिन्न संशयस्य निवृत्तौ यानि विज्ञानोपपत्तेः प्राक्तनानि जन्मान्तरे च अप्रवृत्त फलानि ज्ञानोत्पत्ति सहभावीनि च कर्माणि क्षीयन्ते तस्मिन् सर्वज्ञे असंसारिणि परावरे परञ्च कारणात्मना अवरञ्च कार्यात्मना परं तु कारणात्मकम् अस्ति अवरं कार्यात्मकम् तस्मिन् परावरे साक्षात् अहमस्मीति दृष्टे संसार कारणोच्छेदात् मुच्यते इत्यर्थः इति भाष्यं वदति। अतः संसारस्य अस्य कारणीभूता या अविद्या आत्मनः ज्ञाने सति निवृत्ता यदा भवति सः संपूर्णतया मुक्तः भवति। अत्र केवलं किम् एकम् अवशिष्टं भवति एकं प्रारब्धमेव तत्र अवशिष्टं भवति। आगामी सञ्चितम् इति एतद्वयमपि तस्य नश्यति तदेव कर्माणि क्षीयन्ते च अस्य कर्माणि इत्युक्ते प्रारब्ध कारणेनैव वस्तुतया लोके शरीरं सञ्चरति। वस्तुतया परमार्थतया ये वेदांत विचारं कुर्वन्ति ते किं वदन्ति इत्युक्ते ज्ञानिनः कृते प्रारब्धमपि नास्ति प्रारब्धं केवलं शरीरस्यैव कश्चन धर्मः ज्ञानिनः न तथापि शरीरविषये एव वदति प्रारब्धं तु तिष्ठति किन्तु प्रारब्धं तिष्ठति इति अपि वेदान्तिनां मते अलङ्कारवद् तिष्ठति वेदान्तिनां कृते सः अलङ्कारः एव अतएव वयं जीवन्मुक्तान् प्राप्नुमः नो चेत् एतत् ज्ञानं प्राप्य सः संसारात् मुक्तः भूत्वा गच्छति चेत् कुत्र भवति जीवन्मुक्तः जीवन्मुक्तानां दर्शनं कथं भवति तादृशानां महापुरुषाणां सत्सङ्गस्य च प्राप्तिः अस्माकं न भवति नो चेत् एतत् ज्ञानं प्राप्य सः गतः चेत् कः आगत्य एतत् सर्वं वदेत् अतः अन्तः भूत्वा अहं ब्रह्म एव इति सः मुक्तपुरुषः वदति इत्यतः एव उपनिषत् अपि लब्धम् ऋषीणां वचनं सर्वं वयं प्राप्तवन्तः नो चेत् सः केवलम् ऊहां कृत्वा मनसा जानाति चेत् तत्र कदाचित् फ्ला भवति दोषः सम्भवति तत् फ्लॉलेस नॉलेज कुतः लब्धम् तस्य प्रारब्धस्य तत्त्वादेव लब्धम् अस्ति इत्युक्ते एतदेक अन्य पार्श्व प्रदर्शनार्थमेव अतः तस्य प्रारब्धस्य विद्यमानत्वमेव अस्य अलङ्कारः इति एवमपि द्रष्टुं शक्यते प्रारब्धकर्मणः भोगादेव क्षयः उक्तः एवमेव उपपादनीयः सः अद्वैत विद्याचार्य अभावशङ्का च तावदेव परिह्रियते इति भाष्यं वदति यः जीवन्मुक्तः अद्वैत ज्ञान साक्षात्कृतात्मा अस्ति तस्य कारणमेव तत् अतः एव वयं वदामः प्रारब्धाय नमस्कुर्मः इति वदामः प्रारब्धमेव शरीरे तं स्थापयति तदा अन्तः विद्यमानम् अज्ञानं निवृत्तं सत् कर्माणि क्षीयन्ते अत्र कर्माणि इति अस्ति कर्म कर्मणि कर्माणि कर्म कर्मणि इति द्विवचनं न बहुवचनम् उक्तमस्ति कर्माणि क्षीयन्ते इत्येव परमार्थः मुक्तपुरुष अनुसारं वस्तुतया प्रारब्धं कर्मापि न आगामि कर्मापि नास्ति संचित कर्मापि नास्ति रमण भगवान् उल्लद 40 मध्ये वदति पत्नी त्रययुक्तः यदि कश्चित् मरणं प्राप्नोति तर्हि तस्य तिस्रः अपि पत्न्यः विधवाः भवन्ति एक उदाहरणं किमर्थम् एवमेव दर्शयति अहङ्कारः गतः चेत् तस्य त्रीणि कर्माणि अपि निर्गच्छन्ति अहमस्मि इति यत्र दृष्टं भवति सः जीवन्मुक्तः इति एषः मन्त्रः अग्रिममन्त्रं गच्छामः हिरण्मये परे कोशे विरजं ब्रह्म निष्कलम् तच्छुभ्रं ज्योतिषां ज्योतिः तद्यदात्मविदो विदुः हिरण्मये परे कोशे एषः कोशः कथमस्ति कोशः इत्युक्ते चिन्तयतु एकं खड्गं स्थापयामः तादृश एकः स्यूतः हिरण्मयः अस्ति सः
कोशः हृदयाख्यः कोशः तस्मिन् कोशे आत्मस्वरूपम् उपलब्धं भवति इति वयं पूर्वं दृष्टवन्तः तद् हृदयस्थानं तत्र उपलब्धम् इत्यतः तत् कथमस्ति विरजं रजोरहितं पापरहितं शुद्धं परमं शुद्धं ब्रह्म निष्कलं कलारहितं कला इत्युक्ते पार्ट्स् एव नास्ति सम्पूर्णमेव अस्ति तत् कथमस्ति शुभ्रम् अतीव शुद्धम् इम्माक्युलेट् ज्योतिषां ज्योतिः सर्वप्रकाशकानां प्रकाशकं ज्योतिः गीतायां 13 अध्याये भगवान् वदति ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते एतदुपनिषत्तः एव उद्धृत्य भगवान् तत्र वदति एतत् पदं ज्योतिषां ज्योतिः ज्योतिषां ज्योतिः आत्मविदः आत्मज्ञानिनः तादृशं ज्योतिः विदुः जानन्ति तत् शुभ्रज्योतिः तत् कीदृशमस्ति ज्योतिषामपि ज्योतिः आत्मज्ञानिनः हृदये साक्षात् तदेव अहम् इति यद् जानाति सः एव समाधिः स एव साक्षात्कारः नाम अयमहमस्मि इति अनुभवः एव तस्य दर्शनं न तु साक्षात् विषयीकरणम् इति भावः आत्मत्वेन विदन्ति इति आत्मविदः प्रत्ययानुसारिणो द्रष्टृत्व श्रोतृत्वादि विशेषं परित्यज्य सर्वव्यापके चित् स्वरूपे चित् स्वरूपः आत्मा इत्येवं रूपं प्रत्ययम् अनुसरन्ति इति द्रष्टृत्वादि प्रत्ययानुसारिणो हि बाह्य विषय प्रत्ययानुसारिणः इति न सर्वसाक्षिणं वेदितुं प्रभवन्ति इति भावः इति भाष्यकारः वदति बहिः अहं पश्यामि बहिः शृणोमि जिघ्रामि स्पृशामि इति एतस्य यावत् कालपर्यन्तं प्राधान्यं कल्पयामः वयं तावत् कालपर्यन्तम् आत्मानं वेदितुं ज्ञातुं न शक्नुमः अतः दर्शनं चलतु स्पर्शनं भवतु घ्राणनं भवतु यत्किमपि चलतु किन्तु अस्य सर्वस्य पृष्ठतः यः विज्ञाता अस्ति तस्मिन् श्रद्धा भवतु कदापि ततः श्रद्धायाः त्यागः मा भवतु विज्ञातारम् अरेकेन विजानीयात् इति उपनिषत् वदति तत्र विद्यमान श्रद्धायाः अत्यागः एव श्रेयस्करम् तस्य ज्योतिषः प्रकाशेनैव प्रपञ्चे विद्यमानं सर्वमपि प्रकाशमयं भवति तस्य प्रकाशेनैव जगदपि प्रकाशमानम् अस्ति यस्मात् विरजं निष्कलञ्च अतस्तच्छुभ्रं शुद्धं ज्योतिषां सर्वप्रकाशात्मनामपि अज्ञादीनामपि तज्ज्योतिः अवभासकम् अज्ञादीनामपि ज्योतिष्त्वम् अंतर्गत ब्रह्मात्म चैतन्य ज्योतिर्निमित्तम् इत्यर्थः इति भाष्यं वदति अन्तः विद्यमानस्य तस्य ज्योतिषः कारणेनैव बहिः विद्यमानम् एतत् सर्वमपि दृश्यते इति प्रसिद्धम् अग्रिमम् एकं वयं मन्त्रं पश्यामः सर्वे वयं श्रुतवन्तः तं मन्त्रं न तत्र सूर्यो भाति न चन्द्रतारकम् नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तम् अनुभाति सर्वम् तस्य भासा सर्वमिदं विभाति बहु प्रसिद्धः एषः मन्त्रः तत्र सूर्यः न भाति तत्र सूर्यः न प्रकाशते न चन्द्रतारकं चन्द्रः वा नक्षत्राणि वा तत्र न प्रकाशन्ते नेमा विद्युतो भान्ति इमाः विद्युतः विद्युत् तडित् एतत् सर्वं लाइटनिंग सर्वं तत्र प्रकाशं न करोति कुतोऽयम् अग्निः एषः अग्निः कथं तर्हि प्रज्वलेत् सः नित्यनिरन्तरं प्रकाशमानः अस्ति इत्यतः एव अन्यत् सर्वमपि प्रकाशते तमेव भान्तम् अनुभाति सर्वं तं भान्तं प्रकाशमयं चैतन्यमनु अन्ये सर्वे भान्ति तस्य भासा इदं सर्वमपि विभाति अतएव
परमात्म ज्योतिषा दीपितानि वागादीनि सर्वकरणानि स्वस्व कार्यं निर्वहन्ति इति विदुः प्रतिबोध साक्ष्यात्म भावेन अवस्थितत्वा प्रत्येकं क्षणेपि अस्माकं स्वरूपतया प्रकाशमानमस्ति तत् स्वरूपं तस्यैव प्रकाशेन अन्यत् सर्वमपि प्रपञ्चं प्रकाशितं भवति प्रपञ्चादिकं प्रकाशितं भवति एतेन प्रकाशं गतानि सर्वाणि वस्तून्यपि एतदेव आत्मना यद्यत् प्रकाशते तत्सर्वं किम् आत्मैव आत्मशब्दस्य पर्यायः एव ब्रह्मशब्दः इत्यतः श्रुतिः अत्र एवम् अग्रिमं मन्त्रम् अस्य मुण्डकस्य अन्तिमं मन्त्रम् अग्रिमं मन्त्रं वदति अहं वदामि वयम् अनुवदामः ब्रह्मैवेदममृतं पुरस्तात् ब्रह्म पश्चात् ब्रह्म दक्षिणतश्चोत्तरेण अधश्चोर्ध्वं च प्रसृतम् ब्रह्मैवेदं विश्वमिदं वरिष्ठम् छान्दोग्योपनिषदः एकः मन्त्रः अपि अत्र समानतया अत्र अस्ति पूर्वमपि अस्माभिः उक्तम् आत्मा पश्चात् आत्मा पुरस्तात् आत्मा दक्षिणतः आत्मोत्तरतः आत्मैवेदं सर्वं समानमन्त्रः आशयः अपि अत्र समानः अस्ति छान्दोग्योपनिषत् सामवेदान्तर्गता उपनिषत् मुण्डकोपनिषत् अथर्ववेदान्तर्गता उपनिषत् अतः ब्रह्मैव इदम् अमृतम् इदं सर्वम् अमृतं ब्रह्मैव यद्यद् दृश्यमानं सर्वमपि अमरणधर्मा सः वस्तुविशेषः एव तद् ज्योतिषां ज्योतिः ब्रह्म तदेव सत्यं ब्रह्म विना यद्यदस्ति तत्सर्वम् अत्रैव भाष्यकारः लिखति वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम् अतः एतत् सर्वं वागेव सः केवलं शब्दः एव चेञ्जस् सर्वं केवलं प्रतिभासमात्राणि एव तस्य आश्रयरूपेण विद्यमानं तत् पूर्णवस्तु एकमेव सत्यमस्ति भाष्यकारः वदति निगमनस्थानीयेन मन्त्रेण पुनरुपसंहरति एषः मन्त्रः निगमनस्थानीय मन्त्रः कन्क्लूषन् मध्ये विद्यमानः मन्त्रः अस्मिन् मन्त्रे अल्टिमेट् कन्क्लूषन् किं वदति इत्युक्ते श्रुतिमाता इदं सर्वं ब्रह्मैव तदेव अन्ते कन्क्लूड् करोति यद्यत् पश्यति शृणोति जिघ्रति स्पृशति रुचिं करोति दर्शनं स्पर्शनं घ्राणनं श्रवणम् अथवा द्रष्टा श्रोता अघ्राता रुचिकर्ता चिन्तयिता मन्ता इति सर्वरूपेण त्रिपुटिरूपेण दृश्यमानम् अवभासमानं सर्वमपि तत् पूर्णवस्तु एव एक अंडरलाइन कृत्वा श्रुतिमाता वदति भवान् दोषेण मा चिन्तयतु प्रपञ्चः इति मा पश्यतु एतत् सर्वम् ईश्वरस्य स्वरूपमेव इति अत्र निर्णयं वदति ब्रह्मैवेदम् अमृतं पुरस्तात् ब्रह्म पश्चात् ब्रह्म दक्षिणतः ब्रह्म उत्तरेण अधश्च ऊर्ध्वं च प्रसृतम् सर्वम् उपरि अधः वामतः दक्षिणतः पुरतः पृष्ठतः सर्वं भवतः विद्यमानं दृश्यमानं सर्वमपि ब्रह्मस्वरूपमेव एतद् विश्वमेव सम्पूर्णं ब्रह्मैव किन्तु वयम् एवं न पश्यामः खलु एवं वयं न दृश्यते मृत्तिका इति दृश्यते पर्वतः इति दृश्यते एषः मम विरोधी इति दृश्यते सः दुष्टः इति दृश्यते एषः उत्तमः एवं सर्वविधरीत्या एवं विभिन्नरूपेणैव दृश्यते खलु सा वदति अब्रह्मवत् अब्रह्म प्रत्ययः सर्वम् अविद्यामात्रम् एतद् ब्रह्म स्वरूपं नास्ति इति भवन्तं कः बोधितवान् कः भवन्तम् उक्तवान् एतद् ब्रह्म नास्ति इदानीम् एतद् यन्त्रम् अस्ति सङ्गणकम् अस्ति एतत् सङ्गणकम् इति कः उक्तवान् भवान् एव नाम दत्तवान् भवान् एव एतस्य नाम दत्तवान् एतत् किम् एतत् पुस्तकम् इति अस्ति एतत् पुस्तकम् इति कः उक्तवान् भवान् एव उक्तवान् हे सङ्गणक इति वदति चेत् किम् इति शृणोति वा सङ्गणकं न
तस्य किमपि नाम एव नास्ति, अथवा एतस्य पुस्तकम् इति नाम वयमेव दत्तवन्तः। तत् किम् अस्ति इति वस्तुतः वयम् अन्विष्य अन्विष्य अन्तः गच्छामः चेत् अन्ते मृत्तिका एव अस्ति। मृत्तिकेत्येव सत्यं। मृत्तिका इत्युक्ते भूमिः। भूमेः समीपं हे भूमे त्वं का इति पृच्छति चेत् किं जानाति, जानाति वा? न, अहमस्मि इति बोधः एव तस्य। यः पृथिव्यां तिष्ठन् इति वयम् एकं पूर्वं मन्त्रं दृष्टवन्तः। तस्यापि अस्माकमिव एकमेव अस्ति, सः सत्ताबोधः एव अस्ति। इदानीम् एकः वृक्षः अस्ति इति चिन्तयताम्। वृक्षस्य समीपं गत्वा वयं वदामः आम्रवृक्षः, निम्बवृक्षः, नारिकेलवृक्षः इति वयं वदामः। सः वृक्षः किमपि तत् न जानाति। मैंगो ट्री, जैक फ्रूट ट्री इति सर्वम् आह्वयति चेत् हे आम्रवृक्ष इति आह्वयति चेत् जानाति वा? किमपि न जानाति। वयम् अस्माकं सौकर्यार्थं तत्र एकं नाम दत्तवन्तः। तस्य नाम किं? तस्य इति स्वकीयं किमपि नाम अस्ति वा? तस्य एकमेव नाम अस्ति, अहम् इत्येव तस्य नाम। किम् अस्मि इति अस्तित्वबोधः एव तस्य नाम, किल? इदानीं शुनकः अस्ति गृहे। इदानीं शुनकानां नाम कुरु। एकं शुनकं किमपि नाम उपयुज्य आह्वयामः। विद्यमानानि सर्वाणि आङ्ग्लनामानि उपयुज्य ब्रिटिश् कालादारभ्य एव तदस्ति। ब्रिटिश् जनाः यदा अत्र आसन् तदा तेषाम् उपरि कोपः, तेषाम् उपरि क्रोधः, तद् अन्यथा प्रदर्शयितुं न शक्यते। अतः किं करोति, जानी एवं सर्वं नाम कृत्वा शुनकम् आह्वयति, अथवा शौचालयस्य लण्डन् इत्येव वदन्ति। एवम् अस्माकं कोपं वयं तत्र प्रकटयन्तः आस्म। एतानि सर्वाणि नामानि उपयुज्य शुनकम् आह्वयित्य शुनकः किं जानाति? सः न जानाति। तस्य अन्तः एका सत्ता एव अस्ति। अस्मि इति बोधरूपतया वयं यद् अनुभवन्तः स्मः तमेव अनुभवं सः अपि करोति। आत्मानुभवः इति दर्शनस्थाने वयं किं कृतवन्तः? नामरूपाणि दत्वा वयमेव वञ्चिताः भवामः। तस्य उपरि वयम् एकं लेबल् लेपितवन्तः। लेबल् कारणेन वयं वञ्चिताः भवामः। श्रुति वदति ब्रह्मैव इदम् अमृतम्, इदं सर्वम् अमृतं ब्रह्मैव, सर्वं ब्रह्मस्वरूपतया एव अस्ति। अत्र दृश्यमानं सर्वमपि ब्रह्मैव। अज्ञानकारणेन ब्रह्म विना दृश्यमानम् अन्यत् सर्वमपि वयं पश्यामः। तस्य एकं नाम एव अस्ति, किं? ब्रह्म इत्येव तस्य नाम। ईश्वरः इत्येव तस्य नाम। वस्तुतया ईश्वरः इति कान्सेप्ट् अपि अस्मान् वञ्चयति। ईश्वरः इत्युक्ते वयं चिन्तयामः ईश्वरः कुत्रापि वैकुण्ठे अस्ति, कैलासे अस्ति, अथवा वयं सर्वदा उपरि एवं दर्शयामः। कदापि सः एक लीडर् इव यदा किमपि कष्टमस्ति पोलीस् इव आगच्छति, रक्षणं करोति। एवं बहुविधाः कल्पनाः सन्ति इत्यतः समस्या कुत्र? नारिकेलवृक्षं पश्यामः चेत् वयम् ईश्वरः इति न पश्यामः। सः नारिकेलवृक्षः, एषः शिलाखण्डः, तत् पात्रं, तत् तृणम् इति पृथक् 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 दृश्यते। अन्ते किं? खं वायुमग्निं सलिलं महिं च ज्योतिंषि सत्त्वानि दिशो द्रुमादीन् सरित् समुद्रांश्च किं? हरेः शरीरम्। भागवतं वदति एतत् सर्वमपि हरेः शरीरमेव, हरिः एव। आकाशः, भूमिः, जलं, नदी, एतत् मृगाः, प्राणिनः, पक्षिणः, नक्षत्राणि सर्वाणि अपि हरिः एव, ईश्वरः एव इति वक्तव्यमस्ति। सर्वेषु सः भगवान् एव तद्रूपतया अस्ति इति अस्माभिः वक्तव्यमस्ति। अतः श्रुति वदति ब्रह्मैव इदम्। पुरस्तात् ब्रह्म, सर्वत्र ब्रह्म एव। पश्चात् ब्रह्म, बहिः दृश्यमानम्, अन्तः दृश्यमानम्, पुरतः दृश्यमानम्, पृष्ठतः दृश्यमानम्, वामतः दक्षिणतः ब्रह्मैव इदं विश्वं, विश्वमिदं वरिष्ठम्। अब्रह्म प्रत्ययः सर्वः अविद्यामात्रः। भाष्यकारः वदति रज्ज्वामिव सर्प प्रत्ययः। उदाहरणं तदेव दर्शयति। रज्जुं पश्यामः वयं, रज्जुं दृष्ट्वा सर्पभयं करोतु इति सर्पः उक्तवान् वा? अथवा रज्जुः उक्तवती वा?
अथवा रज्जुः भवतः पुरतः आगत्य सर्प इव अभिनयं करोति वा? किमर्थं वयम् एवं चिन्तितवन्तः रज्जुं दृष्ट्वा सर्पः इति? तादृशचिन्तनकारणेन अस्माकं किमपि हितम् अभवत् वा? किमपि न। तर्हि किमर्थम् एवम् अभवत्? एतस्य किमपि एक्स्प्लनेशन् नास्ति। एतद् अस्माकं शिरोलिखितम्। तद् कियत्पर्यन्तं सः आगतवान्, सः दष्टवान्, सः सामान्यः नागः न, सः राजनागः कृष्णसर्पः, तस्य विषम् अभवत्। केचन जनाः सर्पस्य विषकारणेन मरणं न अनुभवन्ति। सर्पः आगतः समीपम् अभवत् इति कारणेन भयेनैव बहवः जनाः मरणं प्राप्तवन्तः। तदा तस्य सर्वस्यापि रज्जुः, तत्सर्वस्य दायित्वं वयं रज्जोः उपरि स्थापयितुं न शक्नुमः। एवमेव प्रपञ्चे विद्यमानानि बहूनि यानि कान्यपि वस्तूनि भवन्ति, तानि अस्मान् न पीडयन्ति। अस्माकम् अन्तः विद्यमानेन अज्ञानेन अविद्यया वयं बहु कार्याणि तस्य उपरि आरोप्य वयं कष्टम् अनुभवामः। एतद् मदीयम्, एतत् त्वदीयम्, एतद् मम न, एतद् भवतः न, दुःखं कुर्मः। ब्रह्म एकमेव परमार्थ सत्यम् इति वेदानुशासनम् इति अत्र भाष्यकारः लिखति। भाष्यकारः वदति वेदः एकम् अनुशासनं करोति। वेद सर्वदा अनुशासनमेव करोति। इट् डिक्लेर्स्, इट् गिव्स् यू ए कन्क्लूषन्, अल्टिमेट् डेसिषन्। किं निश्चयः? वेद एक निश्चयं वदति। किम्? इदं सर्वं ब्रह्मैव, इदं सर्वं यदयमात्मा। एतद् अङ्गीकुर्मः चेत् पर्याप्तम्। अङ्गीकरोति चेत् आनन्दः भवति। कियत्पर्यन्तम् आनन्दः भवति? कदा आनन्दः भवति? यदा वयम् अङ्गीकारं कुर्मः तदा सिम्पल् भवति, तावदेव भवति। आनन्दः कथं भवति? ब्रह्मरूपेण भवन्तः सर्वे मया द्रष्टव्याः इत्युक्ते कथं? केचन जनाः कदाचित् किमपि अन्विष्यन्ति। किम् अन्विष्यति इति पृच्छति चेत् अहं न जानामि किम् अन्विष्यामि। किम् अन्विष्यति इत्येव न जानाति चेत् तद्वस्तु कथं लभ्यते? ब्रह्मरूपेण भाति इत्युक्ते अर्थः कः? रागद्वेषादिकं विना, प्रतिबन्धं विना शान्त्या दर्शनमेव। किं पश्यति इत्युक्ते आत्मस्वरूपतया पश्यति। तत्र रागद्वेषं विना, त्रिपुटिं विना विद्यमानं दर्शनं तत् श्रुतिः ब्रह्म इति यत् पदं ददाति तत् उपयुज्यैव अन्यत् सर्वमपि वयं निवारयितुं शक्नुमः। तेन एकेन सम्मार्जनेन सर्वमपि प्रपञ्चं ब्रह्मरूपेण द्रष्टुं शक्नुमः। तस्य वदन्ति शब्दानुविद्ध समाधिः। शब्दस्य उपयोगं करोतु। सर्वं खल्विदं ब्रह्म, सर्वं तत् यदयमात्मा, सर्वमपि आत्मरूपतया पश्यतु। सर्वं दृश्यमानं परमेश्वरस्य स्वरूपमेव। कस्यापि अन्यत् किमपि वास्तविकं स्वरूपं नास्ति। इतोपि कतिवारं वक्तव्यं? वेदमात्रा आरम्भतः तदेव पुनः पुनः भिन्न भिन्न शब्दैः श्रुतिः बोधयति। एतत् सर्वमपि भवतः आत्मस्वरूपेण द्रष्टव्यम् इति श्रुतिः अनुशासनं करोति, नियमनं करोति। एतद्वक्तुमेव मम उपस्थितिः, एतद्वक्तुमेव अहम् आगतः, सर्वं खल्विदं ब्रह्म इति उक्त्वा अत्र द्वितीयं मुण्डकं समाप्य तृतीयमुण्डके प्रवेशं, नूतनविषयम् एकं स्वीकृत्य प्रवेशं वयं कुर्मः। प्रसिद्धम् एकम् उपमानम् अत्र श्रुतिः दर्शयति। एषः यः जीवः सः परमेश्वरः। जीवः अस्ति, परमेश्वरः अस्ति इति तद् उपमानम् अत्र एक प्रसिद्ध अलिगिरि दर्शयति। प्रसिद्धः मन्त्रः। अग्रिममन्त्रं वयं पश्यामः। द्वा सुपर्णा सयुजा सखाया समानं वृक्षं परिषस्व जाते तयोरन्यः पिप्पलं स्वादु अत्ति
अनश्नन् अन्यो अभिचाकशीति द्वा सुपर्णा सयुजा सखाया समानं वृक्षं परिषस्व जाते तयोरन्यः पिप्पलं स्वाद्वत्ति अनश्नन् अन्यो अभिचाकशीति। पूर्व मुंडके ब्रह्म इत्युक्ते किं तत् कथं प्राप्तव्यम् इति उपायः सूचितः। धनुर्गृहीत्वा औपनिषदं महास्त्रम् इत्यादि सर्वमपि पूर्वे मुंडके उक्तम्। एतत् सर्वं समाप्य पुनः श्रुतिः वदति शरीरम् इति वृक्षे पक्षिद्वयम् उपविशति इति उपमानं ददाति। द्वा सुपर्णा, अत्र श्रुति द्वा सुपर्णा इति अस्ति, अस्माभिः द्वौ सुपर्णौ इति स्वीकरणीयं, सर्वं द्विवचन रूपेण स्वीकरणीयं। शोभनतमौ सुपर्णौ, स्वर्णवर्णे विद्यमानौ द्वौ पक्षिणौ, पक्षिद्वयमस्ति, द्वौ अपि कीदृशौ स्तः? सुवर्णवर्णे विद्यमानौ। सयुजौ, सर्वदा संयुक्तौ भवतः, सर्वदा मिलितौ भवतः। सखायौ, समानं ख्यानम्, ययोः अस्ति सः सखा, ज्ञानं विचारः चिन्तनं यस्य अस्ति सः सखा। तौ अपि द्वौ अपि पक्षिणौ सखायौ किं कुरुतः? समानं वृक्षं परिषस्व जाते, एकस्मिन्नेव वृक्षे द्वौ अपि उपविशतः। वृक्षमिव उच्छेदन सामान्यात् शरीरं वृक्षं, शरीरम् इत्येतस्य वृक्षेण सह उपमानं कृतमस्ति। वृच्यते इति वृक्षः, यस्य कर्तनं सम्भवति, यं वयं कर्तयितुं शक्नुमः सः वृक्षः। शरीराख्यं वृक्षं कालपुरुषः किं करोति? सर्वदा कर्तयन् अस्ति। टक् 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 इति अस्ति वा? श्रूयते वा? It is not the sign of life, it is the sign of death. Clinically पश्यामः चेत् एतद् sign of जीवनम् इत्येव वैद्याः वदन्ति, किन्तु वेदान्तशास्त्रं किं वदति इति जानाति वा? एतत् तस्य कालपुरुषस्य कर्तनमस्ति। यदा कर्तनं समाप्तं वृक्षः पतति चेत्, यदा वृक्षः पतति तदा जीवाख्यः पक्षी उड्डयते। सः तत्र न पतति, सः तेन वृक्षेण सह न पतति, सः उड्डयते। पक्षी अत्र अस्ति तावदेव, किन्तु सः अस्य शरीरस्य आश्रयं कुर्वन् नास्ति। एषः वृक्षः पतति चेत् सः जीवः उड्डयते। वयं पश्यामः कति जनानां वार्ताः, महापुरुषाः एकक्षणेन कुत्र गताः तावदेव। वैद्यं द्रष्टुं गच्छामि इति मार्गे मरणं प्राप्नोति। महापुरुषः, तस्य आश्रये बहवः संस्थानानि सन्ति। कुत्र किं भवति, कदा कथं भवति, सर्वं किमपि वयं वक्तुं न शक्नुमः। तादृशः एषः वृक्षः। तत्र अन्तः विद्यमानौ पक्षिणौ, द्वौ पक्षिणौ उपविष्टौ। द्वयोः मध्ये किं करोति? एकः पक्षी पिप्पलं स्वादु अस्ति, फलम् अनुभवति। कर्म करोति, कर्मणः फलम् अनुभवति इत्युक्ते उपभोगं करोति। नेत्राभ्यां रूपं पश्यति, कर्णाभ्यां शब्दं शृणोति, त्वचा स्पर्शं करोति, विषयाणाम् अनुभवं कुर्वन् कुर्वन् तस्य स्वर्णवर्णः गतः। स्वर्णवर्णे यः आसीत् सः कृष्णवर्णीयः जातः। तद्मात्रं न, एवं कर्म कुर्वन् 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 एकस्मात् पक्षितः एषः पक्षी दूरम् आगतः। उपरि उपविष्टः पक्षी न भुङ्क्ते न वा किमपि करोति।
एषः पक्षी किम् इतोपि फलं लभ्यते वा इति पश्यन् अस्ति। वस्तुतः एषः मन्त्रः ऋग्वेदे प्रसिद्धः मन्त्रः अस्ति। ऋग्वेदे अतीव प्रसिद्धतया विद्यमानः एषः मन्त्रः अत्र अथर्वणे अस्माभिः स्वीकृतमस्ति। एतदेव भागवतेऽपि अस्ति। सुपर्णावेतौ कृतनीडौ हि वृक्षे। द्वयोः पक्षिणोः मध्ये एकः पक्षी किं करोति, निरन्तरं भोगेन उपरि विद्यमानात् पक्षितः दूरमागतः। दयोः परिष्वक्तयोः अन्यः एकः क्षेत्रज्ञः लिंगोपाधिः वृक्षमाश्रितः पिप्पलं कर्मनिष्पन्नं सुखदुःखलक्षणं फलं स्वादु अनेक विचित्र वेदना स्वादरूपं स्वादु इति भक्षयति उपभुङ्क्ते अविवेकतः इति भाष्यकारः लिखति। तत्रत्यः जीवः बहूनि फलानि अनुभूय दुःख समये रोदनं करोति, सुख समये आनन्दम् अनुभवति। एवमेव सः अनुभवन् यथा पेण्डुलमिव सः अनुभवति। अनश्नन् अन्यः पक्षी किं करोति, किमपि न खादति, साक्षिरूपेण शान्ततया शिवम् इव उपविशति, किमपि अकुर्वन् मौनम् उपविशति। एषः अधः उपविष्टः पक्षी किं करोति, बहूनि फलानि खादन् अम्लानि फलानि खादन् दुःखं प्राप्नोति, मधुरं फलं प्राप्नोति चेत् सुखं प्राप्नोति। बहूनि दुःखफलानि प्राप्नोति चेत् किं करोति, उपरि उपविष्टं पक्षिणं पश्यति। सः पक्षी प्रशान्तरूपेण उपविशति। तं पक्षिणं वयं लोके सद्गुरुः इति वयं द्रष्टुं शक्नुमः। सत्संगं महापुरुषं वा वयं यदा पश्यामः तदा अस्माकं कृते तद् बहु अर्थवद्रूपेण अस्ति। इत्युक्ते कः अर्थः, वयं सर्वे सम्यक् बहूनि दुःखानि अनुभूतवन्तः चेत् शान्तान् जनान् दृष्ट्वा वयम् आनन्दम् अनुभवामः। भागवतेऽपि एकम् अवधूतं दृष्ट्वा सः महाराजः अपि तादृशमेव ब्रूहि आत्मनः आनन्दकारणं जनेषु तप्यमानेषु कष्टमनुभवत्सु जनेषु भवान् कथमस्ति, कष्टमेव न अनुभवति। गंगाम्भस्थ इव द्वीपः इव अस्ति भवान्। गंगा जने वनाग्निः यत्र अस्ति तत्र भवान् गंगायां निमग्नः द्वीपः इव भवान्। कथं जनेषु सर्वेषु कष्टम् अनुभवत्सु भवान् कथम् आनन्देन अस्ति, कमपि दृष्ट्वा एवं प्रष्टुं शक्यते वा, भवान् कथम् आनन्देन अस्ति। इदानीम् अस्माकमेव स्वभावः, यः कोऽपि रोदनं कुर्वन् मार्गे गच्छति चेत् वयं चिन्तयामः पावं तस्य किमपि कष्टमस्ति अतः सः रोदिति। यः कोऽपि आनन्देन सन्तोषेण अस्ति चेत् वयं किं सः किमर्थं हसन् अस्ति। आनन्दस्य कृते अस्माकम् एकं कारणम् आवश्यकं, दुःखस्य कृते वयं सम्यक् समाहिताः, दुःखमस्ति वा किमपि तस्य पृष्ठतः कारणं भवति। यं कमपि दृष्ट्वा वयं चिन्तयामः वा एतस्य इतोपि किमर्थं हार्ट् अटैक् एव न अभवत्, सः किमर्थं स्वस्थः अस्ति इति कोऽपि चिन्तयति वा। तादृशं विचित्रं स्वभावं वयं पश्यामः। एषः पक्षी अपि यदा कष्टम् अनुभवति तदानीम् उपरि उपविष्टं पक्षिणं पश्यति। अतः एवमेव अस्माकम् अन्तः अपि एषः जीवः परमेश्वरं कदा पश्यति इत्युक्ते दुःखानि अनुभूय उपरि दर्शनसमये साक्षिरूपेण उपविष्टस्य तस्य दर्शने प्रशान्ततया कुत्रापि अगृहीतः अबद्धः सन् उपविष्टं तं दृष्ट्वा एषः मयापि तत्र गन्तव्यम् इति इच्छति। किञ्चित् तस्य अभिमुखं गच्छति, पुनः फलद्वयं खादित्वा पुनः पृष्ठतः आगच्छति, पुनः तं विस्मरति। एवमेव किंचित भाग्यम अधिकं चेत् ईश्वरः अधिकानि अम्लफलानि तस्मै पक्षिणे ददाति। यदा सः अधिकम् अम्लफलं प्राप्नोति तदा सः स्वस्य समीपम् आकर्षणाय ईश्वरस्य समीपम्, ईश्वर एवमेव करोति, स्वस्य समीपम् आकर्षणाय दुःखानि ददाति। आट्कोळ्ळुदल् इत्युक्ते एवमेव तडित् आट्कोळ्ळल्, एतदेव ईश्वरस्य कार्यं, नान्यः मार्गः नास्ति। न दुःखं दुःखाय स्यात् इति श्रुतिमातृगीः। दुःखं दत्वा दत्वा सः अस्मान् सर्वान् स्वस्य समीपम् आकर्षति। अग्रिमं मन्त्रं
केवलम् उच्चार्य वयं स्थगयामः। अग्रिमवर्गे तस्य अनुवर्तनं कुर्मः। समाने वृक्षे पुरुषो निमग्नो अनीशया शोचति मुह्यमानः जुष्टं यदा पश्यत्यन्यमीशम् अस्य महिमानम् इति वीतशोकः। समाने वृक्षे पुरुषो निमग्नः अनीशया शोचति मुह्यमानः जुष्टं यदा पश्यत्यन्यमीशम् अस्य महिमानम् इति वीतशोकः। तस्य शोकः गतः भवति, वीतशोको भवति सः इत्येव अग्रिममन्त्रे सः वदति। वयम् एतस्य अध्ययनं विस्तरेण अग्रिमवर्गे करिष्यामः। अत्र वयं स्थगयामः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु।